इदानीं भवतां समक्षं सूर्यसिद्धान्तस्य यः खलु पाठः निर्धारितः वर्तते ज्यासाधनम् इति विषयम् अवलम्ब्य भवतां समेषामपि पुरतः तावत् ये केऽपि सिद्धान्ताः सन्ति यद् गणितस्य वैशिष्ट्यं वर्तते ज्यासाधनस्य या विशेषता च वर्तते सर्वमपि उपस्थापयामि तावत्। भवन्तः सर्वेपि जानन्ति यत् अस्माकं ग्रहगणनायाः यद् मूलं वर्तते स तु ग्रहमेव वर्तते। ग्रहज्ञानं विना ग्रहगणना न कर्तुं शक्यते। अतस्मादेव कारणात् ज्योतिषशास्त्रे ग्रहानेनस्य या प्रक्रिया प्रतिपादिता वर्तते, या परंपरा च प्रतिपादिता वर्तते, यद् वैशिष्ट्यं च वर्णितं वर्तते तत् सर्वमपि सिद्धान्तग्रन्थेषु निबद्धं वर्तते। सिद्धान्तग्रन्थम् अवलम्ब्य तावत् यः खलु विचारः आगच्छति, यः सिद्धान्तः आगच्छति, तया एव रीत्या तया एव सरणिया अस्माभिः किमपि ग्रहगणना कर्तुं शक्यते। इदानीं ज्यासाधनम् इति विषयम् अवलम्ब्य भवतां समक्षं यद् वैशिष्ट्यं वर्तते तत् सर्वमपि उपस्थापयामि। ग्रहज्ञानं ज्योतिषशास्त्रेण कर्तुं शक्यते। ये खलु अस्माकं ग्रहाः सन्ति ते सर्वेपि आकाशे स्वस्ववृत्तात्मके क्षेत्रे गच्छन्ति। वयं खलु सर्वेपि जनाः भूमौ एव वसामः। भूमौ कीदृशी स्थितिः भवति, ततः आकाशस्य स्थितिः वा कीदृशी भवति, कथं तस्य आकाशस्य ज्ञानम् अस्माभिः कर्तुं शक्यते, अथवा खस्थाः ग्रहाः केन प्रकारेण अस्माकं क्षितिजे आगच्छन्ति तेषां समेषामपि विचारः अत्र कर्तुं शक्यते। ज्या संसाधने या प्रक्रिया प्रतिपाद्यते अस्माकं शास्त्रे तया प्रक्रियया किम् अवाप्स्यते तावत्, किं च फलम् अस्माभिः लभ्यते, कः खलु लक्ष्यः भवति अस्य पाठस्यास्य, एतस्य विचारः सर्वप्रथमम् अस्माभिः क्रियते। अनेन पाठेन ज्या संसाधने नैपुण्यम् आगमिष्यति। अर्थात् ज्यासाधनं केन प्रकारेण कर्तव्यं, कया रीत्या एतस्य प्रक्रिया अस्माकं शास्त्रेषु उपनिबद्धा वर्तते, एतस्य ज्ञानं ज्यासंसाधने एव कर्तुं शक्यते। अतस्मादेव कारणात् ज्यासाधने नैपुण्यम् आगमिष्यति। एवं च ज्याचापयोः ज्ञाने वयं सर्वेपि जनाः दक्षाः भविष्यन्ति। अर्थात् ज्यासाधनं केन प्रकारेण भवति, कथम् अस्माकं ज्योतिषशास्त्रे एतस्य सिद्धान्तः प्रतिपादितः वर्तते, केन प्रकारेण च एतस्य आनयनम् अस्माभिः कर्तुं शक्यते, एतेन पाठेन सर्वेपि दक्षाः भविष्यन्ति। एवमेव ज्यासंसाधनस्य या प्राचीना परंपरा वर्तते तस्य वास्तविक स्थिति ज्ञाने वयं सर्वेपि समर्थाः भविष्यन्ति। कथम् एतस्य आनयनम् अस्माभिः कर्तुं शक्यते, केन प्रकारेण वा ज्यासंसाधनं कर्तुं शक्यते, एतत् सर्वमपि यत्र वर्णितं वर्तते। एवं च ज्यासाधनस्य एका प्रक्रिया वर्णिता वर्तते, एका सरणी वर्णिता वर्तते अस्माकं शास्त्रे। तया एव सरण्या, तया एव परंपरया ज्यासाधनम् अस्माभिः कर्तुं शक्यते। अतः प्रक्रिया ज्ञाने कुशलः भविष्यति। अनेन प्रकारेण बहवः उद्देश्याः तत्र सन्ति अस्माकम् अस्य पाठस्यास्य। इदानीं ज्यास्वरूपं यत् अस्माकं शास्त्रे वर्णितं वर्तते, या प्रक्रिया च वर्णिता वर्तते, तत् सर्वमपि उपस्थापयामि। भवन्तः सर्वेपि जानन्ति पटज्ञानं यथा तन्तुज्ञानं विना न कर्तुं शक्यते, न भवितुं शक्नोति, तथैव ज्याज्ञानं विनैव ग्रहगोलज्ञानं न कदापि कर्तुं शक्यते। यतोहि ये खलु अस्माकं ग्रहाः सन्ति ते आकाशे स्वस्वकक्षासु गच्छन्ति। तत्र परिभ्रमणशीलानां ग्रहाणां गणना केन प्रकारेण भवति, कया रीत्या वा कर्तुं शक्यते, भूमौ स्थितजनाः केन प्रकारेण एतस्याः परम्परायाः गणना कुर्वन्तीति इत्यस्य ज्ञानम् अत्र कर्तुं शक्यते अस्माभिः। न केवलं ज्यासाधनमेव अस्माकं सिद्धान्तग्रन्थेषु प्रतिपादितं वर्तते, अपि तु कोज्यासाधनम्, उत्क्रमज्यासाधनम्,
अनेन प्रकारेण बहूनां ज्ञानं संसाधनमत्र विहितं वर्तते। यद्यपि ग्रन्थोऽयम् आर्षग्रन्थः वर्तते, लिखितग्रन्थेषु अन्यतमः अयं ग्रन्थः वर्तते, अस्य स्थानमपि अतीव महत्वपूर्णं वर्तते। अतः येन प्रकारेण ग्रन्थस्यास्य महत्वपूर्णं स्थानं वर्तते तथैव ज्ञासाधनस्यापि। ज्ञागणितं विना ग्रहज्ञानस्य ग्रहगोलज्ञानस्य वा स्थितिभेदने न कोऽपि दक्षः भवितुम् अर्हति। अतस्मादेव कारणात् ज्ञासाधनम् आचार्यैः स्पष्टाधिकारे प्राथम्येन निरूपितम् इति मन्ये तावत्। यतो हि मध्यमाधिकारी यद् मानम् अस्माभिः आनीयते, यत् स्वरूपं च अस्माभिः परिगण्यते, तत् सर्वमपि अनुमानितं सदृशम् अर्थात् मध्यमम् एव भवितुम् अर्हति। अर्थात् मध्यम मानेन केन प्रकारेण स्पष्टग्रहाणां संसाधनं कर्तुं शक्यते, केन प्रकारेण वा भवतीति इत्यस्य ज्ञानं स्पष्टाधिकारे प्रतिपादितं वर्तते। अत्र स्पष्टाधिकारी भवन्तः पश्यन्तु, ज्ञासाधनं सर्वप्रथमम् आचार्येण परिगणितं वर्तते। अर्थात् ज्ञागणितम् इत्यस्य आद्यं स्थानं तैः दत्तम् इति। तत्र ज्ञा इत्यस्य पदस्य ज्यार्धपदेनापि व्यवहारः अस्माकं ज्योतिषशास्त्रे क्रियते। ज्या मौर्वी संजिनी इत्यस्य व्यवहारः अमरकोशकारेण कोशग्रन्थे कृतं वर्तते। एवं च यदि भवन्तः पश्यन्तु, ज्योतिषशास्त्रे किं स्वरूपं भवति, गोले या परिभाषा वर्णिता वर्तते तत् कीदृशं स्वरूपं प्रतिपादितं वर्तते, तत् वर्तते प्रान्तद्वय गता रेखा जीवा चापस्य कथ्यते। अर्थात परिधि प्रांत स्पर्शनी जा रेखा गच्छति तस्य रेखायाः यदि चापं वर्तते, तस्य चापस्य यदमानम् अस्माभिः परिगण्यते सा जीवा नाम्ना ख्यायते तावत्। अस्य नाम जीवा ज्यावा इति व्यवह्रियते। एवं यदि इदानीम् आधुनिके गणितशास्त्रे यद् व्यवहारः यः व्यवहारः खलु अस्माभिः गृह्यते, यद् व्यवहारः वा क्रियते, यदि इदं सर्वम् अपि अस्माभिः दृश्यते चेत् किं भवति, एकस्या कस्यापि समकोण त्रिभुजस्य एकभुजमानं यदा तस्य कर्णेन विभज्यते चेत् किं भवति, तस्य सम्मुखस्य भुजस्य ज्या भवति। अर्थात सर्वदा अनया प्रक्रियया यद् मानम् अस्माभिः गृह्यते स तु दशमलव भिन्नमाने एव समायाति। अंक माध्यमेन तस्य परिणामस्य अंकनम् अत्र न वर्णितं वर्तते, तत्र तु दशमलव भिन्नमाने एव वर्णितं वर्तते। यद्यपि अस्माकं ज्योतिषशास्त्रे एतस्य स्वरूपम् अंकगणिताधारेण वर्णितं वर्तते। एवं च एकं मानम् एतादृशं सुनिश्चितम् आचार्येण कृतं वर्तते, सुनिश्चितं वर्तते यत्र ज्या चापयोरभेदः सम्बन्धः भवति, ततः एव ज्यामानं तावत् प्रसरति। इतो अग्रे अर्थात यद् स्थानं तैः निर्धारितं वर्तते 25+102 ततोप्यधिकचापमाने ज्यात् संसाधनम् अस्माभिः कर्तुं शक्यते। 25+102 माने ज्यात् चापयोर्मध्ये अभेदः सम्बन्धः भवितुम् अर्हति। अतः तत्र अस्माभिः कदापि ज्यासाधनं न कर्तुं शक्यते। यदि 25+102 मानात् अधिकं चापमानं जायते तर्हि अस्माभिः ज्या संसाधनम् इत्यस्य या प्रक्रिया अस्माकं शास्त्रे प्रतिपादिता वर्तते तया प्रक्रियया किमपि आनेतुं शक्यते। इदानीं भवतां समक्षं यद् ज्या स्वरूपं वर्तते अस्माकं शास्त्रेषु तत् सर्वमपि उपस्थापयामि। पश्यन्तु चक्रेऽस्मिन् अस्मिन् वृत्तात्मके क्षेत्रे यः खलु वृत्तस्य परिचयः वर्तते, यः खलु आलेखस्य परिचयः वर्तते, तत्तु सर्वप्रथमम् अहम् उपस्थापयामि। अत्र भवन्तः पश्यन्तु के केन्द्रमिति वर्तते। ऊक यद् वर्तते तत्तु त्रिज्यामानं वर्तते, यस्य मानं 38+34 वर्तते। कलात्मक रेखा परिमाणम् एव अस्माकं शास्त्रे त्रिज्या स्वरूपे गृहीतं वर्तते। इदानीं यद् गौ क वर्तते तत्तु ज्या इति वर्णितं वर्तते, यद् गौ वर्तते तत्तु चापं वर्तते। भवन्तः
पश्यन्तु चक्रेस्मिन् कीदृशं स्वरूपम् अस्माकं ज्या इत्यस्य भवतीति। अनेन प्रकारेण यदि भवन्तः पश्यन्ति यत् कीदृशं स्वरूपं गणितादि व्यवहार्यस्य भवितुं शक्नोति भवति इति वा। आचार्य भास्करेण यथा परिधि व्यासयोः मध्ये यः सम्बन्धः खलु वर्तते, व्यासे भनन्दाग्निमिते विभक्ते खबाण सूर्यै परिधि स सूक्ष्मः, अनया रीत्या एव अस्माभिः त्रिज्यामानं शास्त्रेषु परिगणितं वर्तते। शास्त्रेषु यद् त्रिज्यामानं वर्णितं वर्तते तत्तु अनेनैव रीत्या आनीतमिति वर्तते। अनया एव रीत्या अभीष्टकर्कटेन उत्पादितं यद् वृत्तं भवति चतुर्धा यदि विभज्यते चेत् व्यासरेखा भवति, त्रिज्यामानं वा भवति। तथैव व्यास त्रिज्ययोः सम्बन्धः यः वर्तते तथैव वर्तते यथा भू परिधि भू व्यासयोर्मध्ये भवति इति। अनेन प्रकारेण यद् गणितात्मकं स्वरूपमस्य भवति तत् सर्वमपि भवतां समक्षम् उपस्थापयामि। पश्यन्तु अत्र कीदृशं स्वरूपं भवति। चक्रेस्मिन् षष्ट्युत्तरत्रिशतम् इति अंशात्मकं मानम् अस्माकं शास्त्रे परिगणितं वर्तते। यदि अस्य कला व्यवहारः अस्माभिः क्रियते तर्हि किं भवति, 600,000 परिमितं चक्रकला भवति। यदि अनुपातः अस्माभिः क्रियते भनन्दाग्निमिते परिधौ खबाण सूर्यः मितो व्यासः तदा चक्रकलात्मक परिधौ किमिति। अस्य मानं यदि अस्माभिः परिगण्यते चेत् स्वरूपं किं भवति, व्यासः आगच्छति। पश्यन्तु तावत् अस्माकं शास्त्रेषु ज्या साधनस्य ज्या प्रक्रिया प्रतिपादिता वर्तते सूर्यसिद्धान्ते ग्रन्थेऽस्मिन् तत् कीदृशं वर्तते। अन्यत् यद् वैशिष्ट्यं वर्तते अस्माकं संस्कृतवाङ्मये सर्वमपि इत्थं वक्तुं प्रभवामि यत् गणितशास्त्रम् अपि श्लोकेषु निबद्धं वर्तते। श्लोके कीदृशं स्वरूपं गणितस्य भवति इति सर्वमपि प्रतिपादितं वर्तते। गुणनं, भाजनं, विभाजनं, शोधनं, योजनं वा इत्यादिकं सर्वमपि श्लोके निबद्धं वर्तते। इदानीं सूर्यसिद्धान्ते ग्रन्थेऽस्मिन् ज्यानयनस्य ज्या प्रक्रिया प्रतिपादिता वर्तते श्लोकमाध्यमेन तस्य यद् मूलस्वरूपं वर्तते स तु इत्थं वर्तते। राशिलिप्ताष्टमो भागः प्रथमं ज्यार्धमुच्यते तत्तद्विभक्तलब्धोन मिश्रितं तद्द्वितीयकम् आद्ये नैव क्रमात् पिण्डान् भक्त्या लब्धो न संयुतः खंडका स्युश्चतुर्विंशत्यार्धपिण्डाः क्रमादमि। अर्थात ज्या इत्यस्य आनयनं कया रीत्या अस्माभिः कर्तुं शक्यते इदं सर्वमपि श्लोकेऽस्मिन् स्पष्टरूपेण वर्णितं वर्तते। पश्यन्तु तावत् एकस्मिन् वृत्तपादे 24 ज्या पठिता वर्तते। एवं राशिलिप्ताष्टमो भागः प्रथमं ज्यार्धमुच्यते। अर्थात् एकस्याः राश्याः यद् कलात्मकं मानं वर्तते स तु यदि अष्टभिर्विभज्यते तस्य अष्टमांशः यदि गृह्यते चेत् प्रथमज्या 25,102 परिकल्पितं वर्तते। एवं तस्य मानम् आचार्येण प्रथमज्यारूपेण गृहीतमिति। अर्थात् 25,102 माने ज्या चापयोर्मध्ये अभेदः सम्बन्धः भवति। तत्र ज्या चापयोर्मध्ये किमपि अन्तरं न भवति। यद् ज्या चापमानं भवति तदेव ज्यामानम् अपि भवितुम् अर्हति। इदानीम् अग्रे यत् स्वरूपम् आचार्येण प्रतिपादितं तद् वर्तते तत्तद्विभक्तलब्धो न। अर्थात् प्रथम ज्या यद्मानम् अस्माभिः आनीतं तया यदि प्रथमज्या विभज्यते यः लब्धिश्च गृह्यते यदि सलब्धि पुनः प्रथमज्यायां विशोध्यते चेत् यद् फलं प्राप्यते तस्य यदि संयोजनं प्रथमज्यायां क्रियते चेत् द्वितीयज्यास्वरूपं भवति। अनेन प्रकारेण अन्येषामपि ज्यानां संसाधनम् अस्माभिः कर्तुं शक्यते। एवमेव
पादोन चतुरंशात्मकस्य प्रत्येक खंडस्य या खलु ज्याः भवन्ति ज्या स्वरूपाणि च अस्माकं शास्त्रेषु येन प्रकारेण प्रतिपादितानि सन्ति तानि सर्वाणि एव अत्र वर्णितानि सन्ति। इदानीं भवतां समक्षम् इदानीम् अग्रे यदि अस्माभिः विचार्यते चेत् कीदृशं स्वरूपमस्य भवति इति तर्हि यत् प्रथमं मानम् अस्माभिः गणितक्रियया कृतं साधितं वा अनेन यदि इदं मानम् उनि क्रियते तदा इदं प्रथमं ज्याखण्डं भवति। पुनश्च इदं मानं प्रथमज्यार्धेन युतं तदा प्रथमं ज्यार्धं युते सति यत् स्वरूपं द्वितीयं ज्यार्धम् इत्यस्य भवति तद्भवति 94,चतुश्शतम् इति। पुनश्च द्वितीयं ज्यार्धं यदा प्रथमज्यार्धेन विभज्यते तावत् स्वल्पन्तरत्वात् द्वयं गृह्यते। एवं अनेन प्रकारेण यदि अनेन उनितं यत् प्रथमज्याखण्डं भवति तदा 22,102 इदं द्वितीयं ज्याखण्डं भवति। अत्रानेन द्वितीयज्याखण्डेन यदा योज्यते तदा द्वितीयं ज्यार्धं भवति 1,70,600 इति। इदं तृतीयं ज्यार्धं सिद्ध्यति। अनेन प्रकारेण अस्माभिः समेषामपि ज्ञानं संसाधनं कर्तुं शक्यते। इदानीं भवति पुनश्च इदं मानं प्रथमज्यार्धेन युतं तदा प्रथमं ज्यार्धं युते सति यत् स्वरूपं द्वितीयं ज्यार्धम् इत्यस्य भवति तद्भवति 94,400 इति। पुनश्च द्वितीयं ज्यार्धं यदा प्रथमज्यार्धेन विभज्यते तावत् स्वल्पन्तरत्वात् द्वयं गृह्यते। एवं अनेन प्रकारेण यदि अनेन उनितं यत् प्रथमज्याखण्डं भवति तदा 22,102 इदं द्वितीयं ज्याखण्डं भवति। अत्रानेन द्वितीयज्याखण्डेन यदा योज्यते तदा द्वितीयं ज्यार्धं भवति 1,70,600 इति। इदं तृतीयं ज्यार्धं सिद्ध्यति। अनेन प्रकारेण अस्माभिः समेषामपि ज्ञानं संसाधनं कर्तुं शक्यते। इदानीं भवतां समक्षं तावत् ज्यासाधने यादृशी उपपत्तिः अस्माकं शास्त्रे वर्णिता वर्तते यच्च स्वरूपं प्रतिपादितं वर्तते तम् आधारीकृत्य यदि विचार्यते चेत् कीदृशमस्य स्वरूपं भवति, कथं त्रिज्यामानं कया रीत्या केन प्रकारेण च शास्त्रेषु गृहीतमिति वर्तते तर्हि अनुपातः अस्माभिः आचार्य भास्करेण प्रोक्तरीत्या क्रियते यत् यदि भनन्दाग्निमिते परिधौ खबाण सूर्यमिति व्यासः भवति तदा चक्रकला परिधौ किमिति। अनेन प्रकारेण यद्मानम् अस्माकं पुरतः उपस्थितो भवति तावत् तस्य स्वरूपं भवति व्यासमिति। एवञ्च यदि व्यासस्य विभाजनम् अस्माभिः क्रियते चेत् त्रिज्यास्वरूपम् अस्माकं समक्षं समायाति। अनेन प्रकारेण यत् त्रिज्यामानम् अस्माकं शास्त्रेषु प्रकल्पितं वर्तते तदेव अत्र आयाति। अनया एव रीत्या एवं यः अन्यः उपपत्तिविषये बहुधा विचारणीयः वर्तते स तु आचार्य भास्करेण ज्या इत्यस्य यः खलु अर्थः गृहीतमिति तद्वर्तते ज्यार्धमिति। ज्या ज्यार्धपदे नैव परिगण्यते अस्माकं शास्त्रे। आचार्येण स्वयं भास्कराचार्येण उच्यते चेत् अर्धज्याग्रम खेचरो मध्यसूत्रात् तिर्यक् संस्थो जायते जेन तेन अर्धज्याभि सर्वकर्मं ग्रहणम् अर्धं ज्यैव ज्याभिधानोऽत्र वेद्या। अत्र यदि अस्माभिः दृश्यते चेत् अर्धज्या एव ज्यापदेन अस्माकं शास्त्रे परिगणितं वर्तते। एवं ज्या इत्यस्य अन्यनस्य ज्या प्रक्रिया अस्माकं शास्त्रे प्रतिपादिता वर्तते तस्य स्वरूपं च यद् प्रतिपादितं वर्तते तत्र राशिलिप्ताष्टमो भागः प्रथमं ज्यार्धमुच्यते। यदि अत्र दृश्यते विचार्यते यत् कीदृशी अस्य उपपत्तिः अस्माभिः परिकल्पिता कीदृशम् अत्र स्वरूपं च प्रतिपादितं वर्तते तर्हि यदि अष्टाशत् कला यदि अष्टभिः विभज्यते चेत् स्वरूपं किं भवति 25,102 इति।
यदि अनयोः ज्ञानम् अस्माभिः क्रियते चेत् प्रथमज्या पंचविंशत्यधिकशतद्वयमेव परिकल्पितं वर्तते। श्लोकेन अस्माकं भास्कराचार्येण यत् स्वरूपम् अस्माकं शास्त्रे प्रतिपादितं वर्तते यत् ज्यापदेन अर्धज्या एव गृहीतव्या, यतोहि अत्र ज्या ज्यामानं वर्तते सा अर्धज्या मानेनैव परिकल्पितं वर्तते इति। इदानीं यः विचारणीयः विषयः वर्तते यत् स्वरूपं च वर्तते तद् वर्तते यत् कथं तत्र आद्य स्थाने ज्या परिकल्पिता वर्तते पंचविंशत्यधिकशतद्वयं तत् कथं समायाति, कथम् एतस्य गणना अस्माकम् आचार्यैः कृता, केन प्रकारेण च आनीता, कथम् एतस्य आनयनम् अस्माभिः कर्तुं शक्यते चेत् स्वरूपं भवति साकल्यमुनिवचनात् यत् स्वरूपम् अस्माकं समक्षं तावत् समुपस्थितो भवति तद्भवति वृत्तस्य 96 दंडवत् परिदृश्यते। अर्थात कस्यापि वृत्तस्य यः 96 भागः वर्तते स तु दंडवत् भवति, अर्थात तत्र ज्या चापयोर्मध्ये किमपि अन्तरं नोत्पद्यते। यदि तत्र अन्तरमेव नोत्पद्यते चेत् तस्य यत् स्वरूपं भवति तदेव प्रथमा ज्या अस्माकं शास्त्रेषु प्रकल्पिता वर्तते। यतोहि प्रथमा ज्या पंचविंशत्यधिकशतद्वयमेव परिकल्पितं वर्तते, तत्र ज्या चापयोः अभेदत्वात्। अनेन प्रकारेण अग्रिमा ज्या समायाति अस्माकं समक्षे तस्य ज्या गणितीया प्रक्रिया वर्तते, ज्या च त्रैकोणमितिक संबंधेन यद् गणितं वर्तते तत् सर्वमपि अस्माकं शास्त्रेषु सुरक्षितं वर्तते। अनेन प्रकारेण एव एक विंशाच्च इत्यादि पदेषु आचार्य कमलाकरेण यत्र स्थौल्यम् अस्माकं सूर्य सिद्धान्ते प्रतिपादितं, सिद्धांत शिरोमणौ च प्रतिपादितं वर्तते, तस्य सर्वमपि स्वरूपम् अस्माकं समक्षं निदर्शितम् इति। अनेनैव क्रमेण यदि अस्माभिः विचार्यते चेत् के सन्ति तावत् 24 पिण्डानि ज्या साधने येषां चर्चा शास्त्रकारेण क्रियते, कथं 24 ज्या इव परिकल्पिता वर्तते, एतस्मिन् प्रसङ्गे यदि अस्माभिः विचार्यते चेत् तस्य स्वरूपं किं भवति। आचार्य रङ्गनाथेन स्वयमेव उक्तं यत् स्वेच्छया भगवता स्वच्छया व्रत चतुर्थांशो त्रिराशिमिति 24 ज्या कल्पिता। अर्थात एतद् यत् स्वरूपं वर्तते तत्तु अस्माकं मनसि समायाति यत् स्वयमेव आचार्य सूर्येण भास्करेण वा 24 ज्या खण्डानि एव पठितानि सन्ति। तत्र कीदृशानि सन्ति तानि खण्डानि, कथं च एतेषां सर्वेषामपि आनयनम् अस्माभिः कर्तुं शक्यते। एवं च राशिलिप्ताष्टमो भागो प्रथमं ज्यार्धमुच्यते तत्तत् विभक्त लब्धो न मिश्रितं तद्द्वितीयकम् इत्यादि पदेन ज्या समायाति, ज्याश्च संख्याः अस्माकं पुरतः समायान्ति, तेषां समेषामपि गणना केन प्रकारेण अस्माभिः कर्तुं शक्यते। अथवा च शास्त्रे यानि 24 ज्या खण्डानि प्रतिपादितानि सन्ति तानि कीदृशानि सन्ति प्रसङ्गेऽस्मिन् स्वयमेव ग्रन्थकारेण तावत् उच्यते यत् केन प्रकारेण अस्माकं शास्त्रे 24 ज्या खण्डानि प्रतिपादितानि सन्ति तद् सन्ति यथा भवतां पुरस्तात् मया उपस्थाप्यन्ते। इदानीं पश्यन्तु तावत् एतस्य स्वरूपं कीदृशं भवति। अर्थात् तत्त्वासिनो अङ्काब्धिकृता रूपभूमिधरर्तवः खाङ्काष्टौ पंचशून्येषा बाणरूपगुणेन्दवः शून्यलोचन पंचैकाश्छिद्र रूपमुनिन्दवः वियच्चन्द्रातिधृतयो गुणरन्ध्राब्मराश्विनः मुनि षड्यम नेत्राणि चन्द्राग्निकृतदस्रकः पंचाष्ट विषयाक्षिणी कुञ्जराशि नगाश्विनः रन्ध्र पंचाष्टकयमा वस्वद्रियङ्कयमास्तथा कृताष्ट शून्य ज्वलना नागाद्री शशि बहनयः पंच लोचन गुणाश्चंद्र नेत्राग्नि बहनयः जमाद्रि बहनि ज्वलना रंध्र शून्यार्णवाग्नयः रूपाग्नि सागर गुणा बस्वग्नि कृत बहनयः। अनेन प्रकारेण अस्माकं ज्योतिष शास्त्रे 24 ज्या पठितानि सन्ति। आचार्येण स्वयमेव 24 ज्या एतादृशानि सर्वाणि अपि नामानि अत्र भवतां पुरस्तात् उपस्थापितानि सन्ति। यतोहि अस्माभिः स्थौल्यं न भवेत्, कुत्रचित् त्रुटिः न भवेत्, कुत्रचित् न कापि बाधा भवेत्। यत् पंचमो ज्या साधनं यत् प्रतिपादितं वर्तते
तस्य स्वरूपं कथं भवति तत्र 16,000 ज्या अस्माभिः साधितः तस्य स्वरूपं कीदृशं भवेत् इत्थं सर्वमपि प्रतिपादितं वर्तते। इदानीं यदि अस्माभिः विचार्यते एतस्य स्वरूपं तथा तदा किं भवति, अर्थात् जहाँ खलु प्रथम ज्या अस्माभिः संसाध्यते स तु 25,000 प्रकल्पितं वर्तते। यदि अंतराणि तत्र अस्माभिः परिगण्यते चेत् शून्य परिमितं भवति। एवं च ज्याखण्डानि अपि न किमपि तत्र संजातानि। एवं च यदि द्वितीय क्रमे या द्वितीया ज्या अस्माकं शास्त्रेषु प्रतिपादिता वर्तते स वर्तते 94,400 इति। यदि तयोर्मध्ये अंतरं समायाति, अंतरं यदि अस्माभिः गृह्यते चेत् किञ्च भवति 25,000। एवमेव यदि ज्याखण्डानि अस्माभिः संसाध्यन्ते तर्हि भवति 24,000 इति। एवमेव क्रमेण यदि तृतीया ज्या अस्माभिः साध्यते चेत् किं भवति 1,70,600 इति। एवं च अनयोर्मध्ये यदन्तरं समायाति तद्भवति 49,400 इति। एवं च यदि ज्याखण्डानि अस्माभिः अन्यते चेत् 22,100 परिकल्प्यते। यथा भवतां पुरस्तात् तावत् चक्रेऽस्मिन् स्पष्टतया दृश्यते। इदानीं या चतुर्थी ज्या समायाति तस्य स्वरूपं भवति 90,800 इति। एवमेव यदि अनयोर्मध्ये अन्तरम् अस्माभिः परिगण्यते चेत् किं भवति 1,70,600 इति। अनेनैव क्रमेण यदि ज्याखण्डानि अस्माभिः संसाध्यन्ते चेत् किं भवति 19,000 इति। एवं भवन्तः पश्यन्तु तावत् अग्रे कीदृशं स्वरूपं भवति। तत्र ज्यामानं क्रमशः वर्धते, एवं च अन्तराण्यपि वर्धन्ते, परन्तु ज्याखण्डानि सन्ति तेषां सर्वेषाम् अपि मानानि अपचीयन्ते तावत्। अनेन क्रमेण या त्रिज्यामानम् अस्माकं शास्त्रेषु प्रतिपादितं वर्तते, पठितं च वर्तते, स तु 24 ज्यामानम् एव गृहीतमिति। अनेन क्रमेण अस्माकं शास्त्रे ज्यास्वरूपं ज्याविषये वा सर्वमपि स्पष्टतया प्रतिपादितं वर्तते। सूर्यसिद्धान्तः यः खलु वाद्यः ग्रन्थः वर्तते, ग्रन्थेऽस्मिन् ज्यासाधनं महत्त्वपूर्णमिति मत्वा आचार्यैः प्राथम्येन स्पष्टाधिकारे सर्वमपि सौक्ष्म्यरीत्या प्रतिपादितम् अस्ति। इदानीं भवतां समक्षं तावत् यद् उपस्थापयामि यत् कुत्रचित् स्थौल्यम् अपि अस्माकं शास्त्रे गृहीतमिति। आचार्येण यथा 1,20,20 इत्यादि श्लोकेऽस्मिन् आचार्य कमलाकरेण अस्य खण्डनम् अपि मण्डनम् अपि कृतं मन्ये तावत् कुत्रचित् तेन खण्डनम् अपि कृतं, कुत्रचित् तेन मण्डनम् अपि कृतं। यदि तत्र विचार्यते कीदृशं स्वरूपं भवति तत् सर्वमपि स्पष्टतया अस्माभिः परिलक्ष्यते। इदानीं यः खलु अन्यः विचारणीयः पक्षः वर्तते स तु मुख्यरूपेण भवतां समक्षम् उपस्थापयामि। कथम् एतस्य स्वरूपं भवति पश्यन्तु तावत् आलेखेऽस्मिन् कीदृशम् अस्य स्वरूपं भवति। इदानीं यदि चित्रं भवद्भिः दृश्यते चेत् अस्य स्वरूपं किं भवति। इदम् एक वृत्तस्य पादात्मकं छिद्रम् एव इदं वर्तते। एकस्मिन् पादे कीदृशं स्वरूपं भवति, कथं च ज्या वर्धते, कथं च अन्तराणि वर्धन्ते, ज्याखण्डानि च अपचीयन्ते, एतत् सर्वमपि भवतां समक्षं तावत् स्वयमेव दृश्यते। पश्यन्तु क्षेत्रेऽस्मिन् भवति किम्, इदम् अ इ उ वृत्तपादे अक चापं वर्तते। एवमेव तन्मानं यद् वर्तते 25,000 इति कलात्मकं शास्त्रेषु गृहीतमिति। इदानीं तज्ज्यार्धं यद् भवति क ग तुल्यं भवति, तदपि 25,000 परिकल्पितं वर्तते। एवं च यद् अच चापं भवति तत्तु 50,400 कलात्मकं परिगणितं वर्तते। एवं तज्ज्यार्धं यद् भवति तत्तु चट अर्थात् 49,400 कलात्मकं क्षेत्रं प्रतिपादितं वर्तते। पश्यन्तु चक्रेऽस्मिन् यदि द्वितीय प्रथम ज्ययोर अंतरम अर्थात चौन मध्ये यदि अंतरम अस्माभिः गृह्यते चेत् तस्य स्वरूपं कीदृशं भवति
पंच एकोनपञ्चाशदधिक चतुःशतं मध्ये यदि पंचविंशत्यधिक शतद्वयं विशोध्यते चेत् प्रथमं ज्याखण्डं भवति। तत्र अजचापं पंचसप्तत्यधिक षड्शतम् इति तज्ज्या जम यद्भवति तस्य एकसप्तत्यधिक षड्शतम् इति कल्पितं वर्तते। अनेन प्रकारेण द्वितीय तृतीय जयोर अंतरं यद्भवति तत्तु जस तुल्यं भवति। अनेन प्रकारेण अस्माकं शास्त्रेषु उपपत्तिः प्रतिपादिता वर्तते। सोपपत्तिकम् एव सर्वमपि गणितेषु निबद्धम् इति। उपपत्तिं विना शास्त्रेषु ग्रह गणनासु न किमपि निर्वहति यत्र। अतः आचार्येण या संख्या च गृहीता अस्माकं ग्रन्थे या च प्रक्रिया गृहीता तस्य औचित्य विषये उपपत्तिमेव अवलम्ब्य किमपि अस्माभिः वक्तुं शक्यते यत् एतस्य स्वरूपं कीदृशं भवति, कथं च एतस्य अध्ययनम् अस्माभिः कर्तव्यम् इति। इदानीं पाठेऽस्मिन् यः पाठः निर्धारितः वर्तते ज्या साधनम् इति, अस्मिन् पाठे भवन्तः पश्यन्तु तावत् अस्य पाठस्य मुख्यरूपेण यः सारः वर्तते, सारांशिका वा उत्पद्यते, तस्य कीदृशं स्वरूपं भवति, कथम् एतस्य अध्ययनेन कः लाभः भविष्यति, एवं यदि अस्माभिः विचार्यते चेत् किं भवति, तत्र प्रत्येक भागस्य अर्थात् 24 ज्यापिण्डानि यानि एकस्मिन् वृत्तपादे पठितानि सन्ति तेषु एकैकस्यापि भागस्य निर्धारणम् आचार्येण यदि अंशात्मकं क्षेत्रे विचार्यते चेत् किं भवति, पादो न चतुः अंशात्मकम् एव खण्डं गृहीतमिति। भवतां समक्षं या सारांशिका प्रतिपादिता वर्तते वृत्तस्य 97 दण्डवत् परिदृश्यते। अर्थात् अत्र चापजयोर्मध्ये किमपि अन्तरं नोत्पद्यते। तस्मादेव कारणात् ग्रन्थकारेण प्रथमा ज्या 25% परिकल्पितम्, यस्य अंशात्मकं मानं यदि अस्माभिः विचार्यते चेत् पादो न चतुः अंशात्मकमेव भवति। कथं 24 ज्या एव परिकल्पिता, विशेषमेन न किमपि ग्रन्थकारेण उल्लेखितं तावत्, न तो किमपि दत्तम् इति मन्ये तावत्। अस्य टीकायाम् आचार्य रङ्गनाथेन स्वयमेव प्रतिपादितं वर्तते यत् भगवता स्वेच्छया व्रतचतुर्थांशो त्रिराशिमिते 24 ज्या कल्पिता। एवं अनुमीयते यत् ईश्वरेच्छया एव इदं एतादृशी संकल्पना कृता यत् एकस्मिन् वृत्तपादे 24 ज्या भवेदिति। यदि विचार्यते अस्माभिः एतस्य स्वरूपं च यदि अस्माभिः दृश्यते चेत् किं भवति, 24 ज्या एव परिकल्पिता वर्तते, यस्य उपपत्तौ सर्वमपि सारल्येन तावत् सौक्ष्म्येन च निबद्धम् इति। इदानीं ग्रन्थेऽस्मिन् ज्या संसाधने पाठे ज्या परिकल्पिता वर्तते स तु अर्धज्या पदेन अवगम्यते अस्माभिः। अर्थात् ज्या भवति सा एव अर्धज्या इति मानेन अस्माभिः संगण्यते। अन्यत् यद् वैशिष्ट्यम् अस्माकं शास्त्रेषु निबद्धं वर्तते तस्य स्वरूपं भवति यत् 25% कलात् न्यून क्षेत्रे यत् चापमानं भवति तदीया एव ज्यामानम् अपि भवति। अर्थात् ज्या चापयोर्मध्ये अभेद सम्बन्धो तत्र भवत्येव। एवं अनेन प्रकारेण यत् ज्यामानम् अस्माकं शास्त्रेषु स्वीकृतं वर्तते तस्य बहूनि क्षेत्राणि सन्ति, बहु विस्तृतम् इदं व्याख्यानम् अपि वर्तते। भवतां समक्षं तावत् सारल्येन सारांशिकार रूपेण च इदं व्याख्यानं मया दत्तं। मन्ये यत् अनेनैव पाठेन ज्या संसाधने ज्या प्रक्रिया वर्णिता वर्तते, यत् स्वरूपम् अस्माकं शास्त्रे वर्णितं वर्तते तत् सर्वमपि स्फुटतया अवगन्तुं सर्वेपि क्षमः भवितुम् अर्हन्ति। धन्यवादाः।